मनसः संतुलनम्। He has a machine gun. गणराज्यमङ्गलकार्यालये मङ्गलवाद्यवादनं प्रचलितं। सर्वत्र चैतन्यपूर्णं वातावरणम् आसीत्। वरपक्षीयाः तथा वधूपक्षीयाः अतिथीनां स्वागतं कृतवन्तः। अन्तःपुरे वधूः सालङ्कृता अभवत्। अभिजितमुहूर्ते वधूवरौ विवाहवेद्याम् आगतवन्तौ। सर्वे जनाः तयोः एव प्रतीक्षां कृतवन्तः। अन्तर्बाष्पः अतुलमहोदयः स्वपुत्रीम् आनीतवान्। तस्य प्रिया पुत्री नन्दिनी अद्य प्रतीकमहोदयस्य स्नुषा भविष्यति। प्रतीकमहोदयस्य पुत्रः प्रसादः सुशीलः सुसंस्कृतः च आसीत्। प्रेक्षागारे बन्धुभगिन्यः तथा च अन्ये आप्तेष्टाः एकत्रिताः। पण्डितैः मङ्गलाष्टकाः गीताः। तदनन्तरं वधूवरयोः शिरसि पुष्पाक्षतवृष्टिभूता। तदनन्तरं युवकैः छायाचित्राणि चित्रितानि। वधूवरौ विशेषासने उपविष्टौ। आप्तेष्टाः नवदाम्पत्याय उपाहारान् दत्तवन्तौ। प्रेक्षागारे अतुलमहोदयः उपस्थितान् जनान् प्रणम्य भोजनार्थं प्रेषयन् आसीत्। तस्य निकटवर्तिनः तेन सह सस्नेहं व्यवहरन्ति स्म। तेषु एकः तस्य जीवश्च कण्ठश्च सुहृत् आसीत्। श्री शशिकान्तलिमये महोदयः। सः भोजनकक्षे सर्वान् हस्तेन मिष्टान्नं पर्यवेशयत्। सर्वे जनाः आतिथ्यं स्वीकृत्य समतुष्यन्। 4 सर्वेषां भोजनं समाप्तम्। अधुना स्त्रियः साश्रुनयनं स्थितवत्यः। अतुलशशिकान्तौ ताः शोकशून्याः कृतवन्तौ। शुभकार्यं सम्पन्नं भूतं। वरयात्रा प्रस्थिता। वधूपक्षीयाः गृहं प्रत्यागच्छन्। हाश् मङ्गलकार्यं निर्विघ्नं भूतं। नन्दिनी प्रमोदिता आसीत्। वरपक्षीयाः अपि कुलीनाः शिष्टजनाः खलु। किं भोः, मां विस्मरसि वा? इदं कुटुम्बकं नन्दिन्याः कृते मया एव सूचितम्। अतुल, इदानीं निश्चिन्तः भव। आं शशि, तव साहाय्येन विना न किमपि सरलम् आसीत्। शतशः धन्यवादाः। तस्यां रात्रौ आबालवृद्धाः श्रमपरिहारं कृत्वा सुखेनैव निद्रिस्ताः। अन्यद्युः सर्वेषां दिनक्रमः आरभत। अतुलः 7 शशिकान्तेन सह बहिः आगच्छत्। तं तस्य गृहं प्रेषयित्वा अतुलः कार्यालयं गन्तुं प्रातिष्ठत्। शशिकान्तः एकस्मिन् गृहसङ्कुले एकस्यां सदनिकायाम् एकाकिनः एव न्यवसत्। अतुलः तत्र वारं वारं गत्वा तस्य एकाकिनतां न्यूनीकरोति स्म। 9 अतुलस्य सदनस्य द्वारघण्टा वादिता। तस्य भार्या इरा द्वारम् उद्घाटितवती। बहिः एकः युवकः आसीत्। शशिकान्तलिमये महोदयः अत्रैव वसति वा? सः अपृच्छत्। न हि, समीपे एव वसति, किन्तु सम्प्रति ग्रामात् बहिः गतवान्। भवान् कः अस्ति? इरा अवदत्। समाप्ते भाषणे सति शशिकान्तः आगच्छत्। इरायाः भाषणं तेन श्रुतम्, अतः तस्यै सः किञ्चित् अकुप्यत्। अयि इरे, एतादृशं किमर्थं वदसि? अहं तु अत्र एव अस्मि। अस्तु, एषः कः? युवकस्य नाम अमितः आसीत्। सः नन्दिन्याः पत्युः प्रसादस्य कनिष्ठः सहकारी आसीत्। प्रसादस्य विवाहे तं शशिकान्तस्य परिचयः भूतः। भोजनोत्तरं शशिकान्तमहोदयेन एतस्य गृहस्य सङ्केतः दत्तः। अत एव अमितः अत्र आगतवान्। इदं सर्वम् आकर्ण्य शशिकान्ताय पुनस्मरणं भूतम्। अमितः एकः परिश्रमशीलः, कार्यनिपुणः तथा समयसूचकः युवकः आसीत्। चिन्ता मास्तु अमित, अभियन्ता भवितुम् अहं तव साहाय्यं करोमि। अहमपि यौवने अभियन्ता एव आसम्। अहं त्वाम् उच्चशिक्षणार्थं बेङ्गलूरुनगरे प्रेषयामि, शशिकान्तः उक्तवान्। तदा अमितः ततः सानन्दं प्रस्थितवान्। प्रवेशद्वारम् उद्घाट्य बहिः आगतवान्। तत्र 2 मनुजौ अतिष्ठताम्। तयोः प्रथमः उक्तवान्, किं भोः, शशिकान्तमहोदयस्य आप्तः अस्ति वा? किन्तु तस्य तु एकमेव आप्तः, अतुलमहोदयः। सः समीपे एव वसति।
अहं तत्र भवतः छात्र अस्मि, सः मम दिग्दर्शकः अस्ति, अमितः उक्तवान्। कः? दिग्दर्शकः शशिकान्तमहोदयः? चित्रपटं दिग्दर्शयति किल? चित्रपटस्य नाम किं? द्रोणार्जुनगाथा। रे अर्जुन, किं पश्यसि? हे गुरो, केवलं खगस्य नेत्रम्। उत्तमम्, इदानीं शरसन्धानं कुरु। सुप्! नेत्रः भेदितः अर्जुनेन। असम्बद्धं तथा अनादरगर्भम् उक्त्वा तौ ततः अगच्छताम्। अमितः ताभ्याम् अकुप्यत्। शशिकान्तमहोदयः भद्रपुरुषः, तस्मै एतौ किमर्थम् उपहसितवन्तौ? शिव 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 इति विचिन्त्य सः ततः प्रातिष्ठत्। शशिकान्तः अमितम् अग्रिमे दिने पुनः आहूतवान्। तस्मै बेङ्गलूरुनगरस्य रेलयानचिटिकाम् अयच्छत्। तत्सहितं किञ्चित् धनमपि अयच्छत्। अमितः शशिकान्तमहोदयाय धन्यवादान् दत्तवान्। शशिकान्तेन एकाय युवकाय धनं दत्तम् इदम् अवगत्य अतुलः झटिति बहिः आगतवान्। अतुलः तां पुनः पुनः आहूतवान्, किन्तु व्यर्थम्। सः शीघ्रमेव शशिकान्तस्य गृहम् आगतवान्। तं पृष्टवान्, शशि, तस्मै धनं किमर्थं दत्तवान्? को अस्ति सः? अतुल, चिन्ता मास्तु, सः मम छात्रः। तस्मै मया उच्चशिक्षणार्थं धनं दत्तं। सः नन्दिन्याः पत्युः सुहृद् अस्ति। तस्य नाम अमित। शशि, किन्तु मां किमर्थं न कथितवान्? अहं तु तं नैव जानामि। युवयोः सम्भाषणं भूतं तदा अहं कुत्र आसम्? अतुलः पुनः पृष्टवान्। अलं चिन्तया अतुल, योग्यः युवकः सः, न तु चौरः। हे राम इत्युक्त्वा अतुलः ततः प्रातिष्ठत्। बहिः तौ एव द्वौ पुरुषौ स्थितवन्तौ, यौ अमितस्य पुरतः शशिकान्तम् उपहसितवन्तौ। पुनश्च प्रथमः अभणत्, अतुलमहोदय, दशकपूर्तिभूता। अधुना अखिले गृहसङ्कुले वयं मिष्टान्नं वितरामः। अतुलः सक्रोधं गृहं प्रत्यागच्छत्। गृहे एका स्त्री आगतवती। सा नन्दिन्याः श्वश्राः सखी आसीत्। तस्याः पत्युः कृते चतुश्चक्रिकां क्रेतुं शशिकान्तेन वचनं दत्तम्। कृपया क्षम्यतां महोदये, सम्प्रति सा चतुश्चक्रिका शशिकान्तस्य अन्यः बन्धुः क्रीतवान्। अतुलः ताम् उक्तवान्। मासद्वयः निर्गतः। अमितः अतुलस्य गृहसङ्कुले प्रत्यागतवान्। प्रथमं शशिकान्तस्य सदनम् आसीत्, किन्तु तत्र न कोऽपि दृष्टः। पिहितं द्वारं प्रपश्य उदासीनमनसा सः बहिः आगच्छत्। बहिः तौ पुरुषौ स्थितवन्तौ। अमितः तं पृष्टवान्, शशिकान्तमहोदयः कुत्र अस्ति? मया किञ्चित् वक्तव्यम्। रे मूर्ख, तव द्रोणाचार्यः रुग्णालये अस्ति। अद्य भेषजदिनाङ्कः अस्ति। कृपया असभ्यं मा वदतु। एतादृशः भद्रः अखिलजगति नास्ति। अमितः उक्तवान्। हे भगवन्, रे मूढ, तव भद्रद्रोणाचार्यः मन्दबुद्धिः अस्ति, मनोरुग्णः अस्ति। सः त्वादृशानां नैकेषां युवकानां स्वप्नपूर्त्यां साहाय्यं कृतवान्। आवामपि आवयोः स्वप्नपूर्ति कृतवन्तौ, तेन दत्तं धनं गृहीत्वा। भोः, किञ्चित् लज्जतु। कियत् अपमानास्पदं ब्रवीति भवान्? अमित त्रस्तम् अवदत्। ततः सत्वरम् अतुलमहोदयस्य सदनम् आगच्छत्। इरां पृष्टवान्, तौ पुरुषौ वारं वारं शशिकान्तमहोदयस्य अपमानं किमर्थं कुर्वतः? तदा इरा तं साद्यन्तम् अकीर्तयत्। पूर्वं तु शशिकान्तः अतुलस्य सदने एव निवसति स्म, किन्तु तस्य आमयात् वारं वारं कलहः आरब्धाः। अतः स्वस्य गृहस्य समीपमेव अतुलः एकस्मिन् सदने शशिकान्तस्य व्यवस्थाम् अकरोत्। सः बहुवारं तेन सह निवसति स्म।
शशिकान्तस्य मानसिकम् असन्तुलनं तयोः बालमित्रतायाः कृते अनर्गलम् आसीत्, षष्ठमूल्यकम् आसीत्। किन्तु एतस्य आमयस्य परिणामः अपि भवति। सम्प्रति अमितः बलिः भूतः। अमितः सर्वं साश्चर्यं श्रुतवान्। दैववशात् तम् एतस्य आमयस्य लाभः भूतः। शशिकान्तेन दत्तं धनं तथा संस्थासङ्केतः, रेलयानचीटिका, इदं तु तस्य अध्ययनार्थं लाभदायकं भूतम्। शशिकान्तः अमितस्य कृते सत्यमेव द्रोणाचार्यः भूतः, दिग्दर्शकः भूतः। इमां घटनां सः इराम् अकथयत्। इरा अपि आनन्दिता। सायङ्काले द्वौ जीवश्च कण्ठश्च सुहृदौ प्रत्यागतवन्तौ। तदा इरा अतुलं सर्वमेव अकथयत्। अतुलः किमपि न उक्त्वा शशिकान्तस्य सदनं गतवान्। तं सप्रेम आलिङ्गत्। तेन मनोरुग्णेन एकं स्वप्नीलं युवकं दिग्दर्शनं कृतं। जनैः अपमानितः अयं मनोरुग्णः अनपेक्षिततया एकस्य आचार्यः भूतः। सत्यमस्ति भोः, अस्मिन् जगति मनसा सन्तुलिताः उपहसन्ति, मनसा असन्तुलिताः पवित्रमनसा दिग्दर्शनं कुर्वन्ति। केषां रक्षणं करणीयम्, अयमेव यक्षप्रश्नः। भवद्भिः एतादृशः शशिकान्तः दृष्टः वा?